శ్రీమాత్రే నమః. అత్యంత అద్భుతమైనటువంటి మణిద్వీప పారాయణాన్ని ఈరోజు మనం వింటున్నాము. మణిద్వీపం అమ్మవారి నివాస గృహం. చాలా గొప్పనైనటువంటిది, మహోన్నతమైనటువంటిది, బహు సుందరమైనటువంటిది. అటువంటి ఈ మణిద్వీప వర్ణన పారాయణ చేసినా స్మరించినా అనేక విధాల లాభాలు కలుగుతాయి. మణిద్వీప పారాయణం నూతన గృహంలో కనుక చేసినట్లయితే ఆ గృహం ధన కనక వస్తు వాహనాలతో శోభిల్లుతుంది. గృహ ప్రారంభ సమయంలో చేసినట్లయితే శీఘ్రంగా గృహ నిర్మాణం కూడా జరుగుతుంది. గృహప్రవేశ సమయంలో చేసినట్లయితే అనేక విధాలైనటువంటి భూదోషాలు తొలగిపోతాయి. కనుక ప్రతిరోజు మణిద్వీప వర్ణన చేసినట్లయితే, ఆ పారాయణాన్ని ఇంట్లో చేసినట్లయితే ఆ కుటుంబ సభ్యులందరికీ కూడా ఆరోగ్యము ఐశ్వర్యం కూడా సిద్ధిస్తుంది. ప్రధానంగా ఈ రోజుల్లో అందరినీ బాధిస్తున్నటువంటి నరదృష్టి వంటి సమస్యలు కూడా తొలగిపోతాయి. కావున ప్రతి వారు కూడా ఇంట్లో మణిద్వీప వర్ణన పారాయణాన్ని నిత్యంగా అలవాటు చేసుకోవటం లేదా పారాయణ చేసిన దాన్ని వినటం అనే దాన్ని కూడా అలవాటు చేసుకోవటం వల్ల అనేక శుభాలు లాభాలు కలుగుతాయి. మణిద్వీప నివాస పారాయణం ప్రతి నూతన గృహంలో చేయటం వల్ల అనేక దోషాలు తొలగిపోవటమే కాకుండా ఎవరైనా పెద్దవారు అంటే ప్రాణాపాయ స్థితిలో ఉన్నటువంటి ఇక వయసు మీరినటువంటి పెద్దవాళ్ళు విన్నా కూడా వారికి అంత్యంలో మోక్షం లభిస్తుంది అని చెప్పడం కూడా శ్లోకంలో చెప్పబడి ఉన్నటువంటిది. ఇది వ్యాసుల వారు చెప్పినటువంటి శాస్త్రవాక్యం. కాబట్టి ప్రమాణపూర్వకంగా నిరూపించబడినటువంటి ఈ స్తోత్ర పారాయణాన్ని ఎవరైతే నిత్యం ఇంట్లో పారాయణ చేసినా విన్నా సకల శుభాలు లాభాలు జయాలు కలుగుతాయి. ఇది సత్యమైనటువంటి వాక్యం. జగదంబ విశ్వపాలని మాతాకి జై. శ్రీమాత్రే నమః. శ్రీ గణేశ శారదా గురుభ్యో నమః. శ్రీ దేవీ భాగవత అంతర్గత స్థిత మణిద్వీప వర్ణన స్తోత్రం. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. స్తోత్రం. వ్యాసౌవాచ బ్రహ్మలోకాదూర్ధ్వభాగే సర్వలోకోస్తి యశ్రుతః మణిద్వీపస్స ఏవాస్తి యత్ర దేవీ విరాజతే సర్వస్మాదధికో యస్మాత్ సర్వలోకస్తత స్మృతః పురా పరాంబయైవాయం కల్పితో మనసేచ్ఛయా సర్వాదౌ నిజవాసార్థం ప్రకృత్యా మూలభూతయా కైలాసాదధికో లోకో వైకుంఠాదపి చోత్తమః గోలోకాదపి సర్వస్మాత్ సర్వలోకోధిక స్మృతః నైతత్ సమం త్రిలోక్యాంతు సుందరం విద్యతే క్వచిత్ ఛత్రీభూతం త్రిజగతో భవసంతాపనాశకం ఛాయాభూతం తదేవాస్తి బ్రహ్మాండానాంతు సత్తమా బహుయోజన విస్తీర్ణో గంభీరస్తావదేవ హి మణిద్వీపస్య పరితో వర్తతే తు సుధోదధిః మరుత్సంఘట్టనోత్కీర్ణ తరంగశతసంకులః రత్నాచ్ఛవాలుకాయుక్తో ఝషశంఖసమాకులః వీచి సంఘర్ష సంజాత లహరీ కణశీతలః నానాధ్వజ సమాయుక్త నానా పోతగతాగతైః విరాజమానః పరితస్తీర రత్నద్రుమో మహాన్ తదుత్తరమయో ధాతు నిర్మితో గగనే తతః సప్తయోజన విస్తీర్ణః ప్రాకారో వర్తతే మహాన్ నానా శస్త్ర ప్రహరణా నానా యుద్ధ విశారదాః రక్షకాని వసంత్యత్ర మోదమానా సమంతతః చతుర్ద్వార సమాయుక్తో ద్వారపాల శతాన్వితః నానాగణైః పరివృతో దేవీ భక్తియుతై నృపా దర్శనార్థం సమాయాంతి యే దేవా జగదీషితుః తేషాం గణా వసంత్యత్ర వాహనాని చ తత్ర హి విమానశత సంఘర్ష ఘంటాస్వన సమాకులః హయహేషాఖురాఘాత బధిరీకృత దిగ్ముఖః గణైః కిల కిలారావైర్వేత్రహస్తైశ్చ తాడితాః సేవకా దేవ సంఘానాం భ్రాజంతే తత్ర భూమిపా
तस्मिन् कोलाहले राजन्न शब्दः केनचित् क्वचित् कस्यचित् श्रूयतेत्यन्तं नानाध्वनिसमाकुले पदे पदे मिष्टवारि परिपूर्णसरांसि च वाटिका विविधा राजन् रत्नद्रुमविराजिताः तदुत्तरं महासारधातुनिर्मितमण्डलः सालोपरो महानस्ति गगनस्पर्शि यच्छिरः तेजसास्याच्छतगुणः पूर्वसालादयं परः गोपुरद्वारसहितो बहुवृक्षसमन्वितः या वृक्षजातयः सन्ति सर्वास्तास्तत्र सन्ति च निरन्तरं पुष्पयुताः सदा फलसमन्विताः नवपल्लवसंयुक्ताः परसौरभसङ्कुलाः पनसावकुलालोध्राः कर्णिकाराश्च शिंशुपाः देवदारुकाञ्चनारा आम्राश्चैव सुमेरवः लिकुचा हिङ्गुलाश्चैला लवङ्गाः कट्फलास्तथा पाटलामुचुकुन्दाश्च फलिन्योजघने फलाः तालास्तमालासालाश्च कङ्कोला नागभद्रकाः पुन्नागाः पीलवस्साल्वका वैकर्पूरशाखिनः अश्वकर्णा हस्तिकर्णास्तालपर्णाश्च दाडिमाः कणिका बन्धुजीवाश्च जम्बीराश्च कुरण्डकाः चाम्पेया बन्धुजीवाश्च तथा वै कनकद्रुमाः काला गुरुद्रुमाश्चैव तथा चन्दनपादपाः खर्जूरयूधिकास्तालपर्णश्चैव तथेक्षवः क्षीरवृक्षाश्च खदिरा चिञ्चा भल्लातकास्तथा रुचकाः कुटजा वृक्षा बिल्ववृक्षास्तथैव च तुलसीनां वनान्येवं मल्लिकानां तथैव च इत्यादितरुजातीनां वनान्युपवनानि च नानावापीशतैर्युक्तान्येवं सन्ति धराधिपा कोकिलारावसंयुक्ता गुञ्जद्भ्रमरभूषिताः निर्यासस्राविणः सर्वे स्निग्धच्छायास्तरुत्तमाः नानाऋतुभवा वृक्षा नानापक्षिसमाकुलाः नानारसस्राविणीभिर्नदीभिरतिशोभिताः पारावतशुकव्रातसारिकापक्षमारुतैः हंसपक्षसमुद्भूतवातव्रातैश्चलद्रुमं सुगन्धग्राहिपवनपूरितं तद्वनोत्तमम् सहितं हरिणीयूधैर्धावमानैरितस्ततः नृत्यद्बर्हि कदम्बस्याकेकारा वैः सुखप्रदैः नादितं तद्वनं दिव्यं मधुस्राविसमन्ततः कांस्यसालादुत्तरे तु ताम्रसालः प्रकीर्तितः चतुरस्रसमाकार उन्नत्या सप्तयोजनः द्वयोस्तु सालयोर्मध्ये सम्प्रोक्ता कल्पवाटिका येषां तरूणां पुष्पाणि काञ्चनाभानि भूमिपा पत्राणि काञ्चनाभानि रत्नबीजफलानि च दशयोजनगन्धो हि प्रसर्पति समन्ततः तद्वनं रक्षितं राजन् वसन्ते नर्तुनानिशम् पुष्पसिंहासनासीनः पुष्पच्छत्रविराजितः पुष्पभूषाभूषितश्च पुष्पासवविघूर्णितः मधुश्रीर्माधवश्रीश्च द्वे भार्ये तस्य सम्मते क्रीडतस्मेरवदने सुमस्तबककन्दुकैः अतीवरम्यं विपिनं मधुस्राविसमन्ततः दशयोजनपर्यन्तं कुसुमामोदवायुना पूरितं दिव्यगन्धर्वैः साङ्गनैर्गानलोलुपैः शोभितं तद्वनं दिव्यं मत्तकोकिलनादितं वसन्तलक्ष्मीसंयुक्तं कामीकामप्रवर्धनं ताम्रसालादुत्तरत्रासीससालः प्रकीर्तितः समुच्चाय स्मृतोऽप्यस्य सप्तयोजनसङ्ख्यया सन्तानवाटिकामध्ये सालयोस्तु द्वयोर्नृपा दशयोजनगन्धस्तु प्रसूनानां समन्ततः हिरण्याभानि कुसुमान्युत्फुल्लानि निरन्तरम् अमृतद्रवसंयुक्तफलानि मधुराणि च
ग्रीष्मर्तुर्नायकस्तस्य वाटिकाया नृपोत्तमा शुक्रश्रीश्च शुचिश्रीश्च द्वे भार्ये तस्य सम्मते सन्तापत्रस्तलोकास्तु वृक्षमूलेषु संस्थिताः नानासिद्धैः परिवृतो नानादेवैः समन्वितः विलासिनीनां बृन्दैस्तु चन्दनद्रवपङ्किलैः पुष्पमालाभूषितैस्तु तालवृन्तकराम्बुजैः प्राकारशोभितो राजञ्चीतलाम्बुनिषेविभिः सीससालादुत्तरत्राप्यारकूटमयशुभः प्राकारो वर्तते राजन्मुनियोजनदैर्घ्यवान् हरिचन्दनवृक्षाणां वाटी मध्ये तयोस्मृता सालयोरधिनाथस्तु वर्षर्तुर्मेघवाहनः विद्युत्पिङ्गळनेत्रश्च जीमूतकवच स्मृतः वज्रनिर्घोषमुखरश्चेन्द्रधन्वासमन्ततः सहस्रशो वारिधारा मुञ्चन्नास्ते गणावृतः नभश्रीश्च नभस्यश्रीस्वरस्यारस्य मालिनी अम्बादुला निरत्नीश्च भ्रमन्ती मेघयन्तिका वर्षयन्ती चिपुणिका वारिधारा च सम्मताः वर्षर्तोर्द्वादश प्रोक्ता शक्तयो मदविह्वलाः नवपल्लववृक्षाश्च नवीनलतिकान्विताः हरितानि तृणान्येव वेष्टितायेद्धराखिला नदीनदप्रवाहाश्च प्रवहन्ति च वेगतः सरांसि कलुषाम्बूनि रागिचित्तसमानि च वसन्ति देवासिद्धाश्च ये देवी कर्मकारिणः वापीकूपतटाकाश्च यै देव्यर्थं समर्पिताः ते गणानि वसन्त्यत्र सविलासाश्च साङ्गनाः आरकूटमयादग्रे सप्तयोजनदैर्घ्यवान् पञ्चलोहात्मकः सालो मध्ये मन्दारवाटिका नानापुष्पलताकीर्णा नानापल्लवशोभिता अधिष्ठातात्र सम्प्रोक्तः शरदृतुरनामयः इषुलक्ष्मीरूर्जलक्ष्मीर्द्वे भार्ये तस्य सम्मते नानासिद्धा वसन्त्यत्र साङ्गनाः सपरिच्छदाः पञ्चलोहमयादग्रे सप्तयोजनदैर्घ्यवान् दीप्यमानो महाशृङ्गैर्वर्तते रौप्यसालकः पारिजाताटवी मध्ये प्रसूनस्तबकान्विता दशयोजनगन्धीनि कुसुमानि समन्ततः मोदयन्ति गणान् सर्वान् ये देवी कर्मकारिणः तत्राधिनाथः सम्प्रोक्तो हेमन्तर्तुर्महोज्ज्वलः सगणः सायुधः सर्वान् रागिणो रञ्जयन् नृपा सहस्रीश्च सहस्यश्रीर्द्वे भार्ये तस्य सम्मते वसन्ति तत्र सिद्धाश्च ये देवी व्रतकारिणः रौप्यसालमयादग्रे सप्तयोजनदैर्घ्यवान् सौवर्णसालसम्प्रोक्तस्तप्तहाटककल्पितः मध्ये कदम्बवाटी तु पुष्पपल्लवशोभिता कदम्बमदिराधाराः प्रवर्तन्ते सहस्रशः याभिर्निपीतपीताभिर्निजानन्दोऽनुभूयते तत्राधिनाथः सम्प्रोक्तः शैशिरर्तुर्महोदयः तपःश्रीश्च तपस्यश्रीर्द्वे भार्ये तस्य सम्मते मोदमाना सहैताभ्यां वर्तते शिशिराकृतिः नानाविलाससंयुक्तो नानागणसमावृतः निवसन्ति महासिद्धा ये देवी दानकारिणः नानाभोगसमुत्पन्नमहानन्दसमन्विताः साङ्गनाः परिवारैस्तु सङ्घशः परिवारिताः स्वर्णसालमयादग्रे मुनियोजनदैर्घ्यवान् पुष्परागमयः सालः कुङ्कुमारुणविग्रहः पुष्परागमयी भूमिर्वनान्युपवनानि च रत्नवृक्षालवालाश्च पुष्परागमया स्मृताः प्राकारो यस्य रत्नस्य तद्रत्नरचिताद्रुमाः वनभूः पक्षिणश्चैव रत्नवर्णजलानि च मण्डपामण्डपस्तम्भासरांसि कमलानि च
प्राकारे तत्र यद्यत्स्मात् तत्सर्वं तत्समं भवेत् परिभाषेयमुद्दिष्टा रत्नसालादिषु प्रभो तेजसास्याल्लक्षगुणः पूर्वसालात् परो नृपा दिक्पाला निवसन्त्यत्र प्रतिब्रह्माण्डवर्तिनां दिक्पालानां समष्ट्यात्मरूपास्पूर्जत्वरायुधाः पूर्वाशायां समुत्तुङ्गशृङ्गापूरमरावती नानोपवनसंयुक्ता महेन्द्रस्तत्र राजते स्वर्गशोभा च या स्वर्गे यावती स्यात् ततोऽधिका समष्टिशतनेत्रस्य सहस्रगुणतः स्मृता ऐरावतसमारूढो वज्रहस्तः प्रतापवान् देवसेनापरिवृतो राजतेऽत्रशतक्रतुः देवाङ्गनागणयुता शची तत्र विराजते वह्निकोणे वह्निपुरी वह्नेश्च सदृशी नृपा स्वाहा स्वधा समायुक्तो वह्निस्तत्र विराजते निजवाहनभूषाढ्यो निजदेवगणैर्वृतः याम्याशायां यमपुरी तत्र दण्डधरो महान् स्वभटैर्वेष्टितो राजन् चित्रगुप्तपुरोगमैः निजशक्तियुतो भास्वत्तनयोऽस्ति यमो महान् नैऋत्यां दिशि राक्षस्यां राक्षसैः परिवारितः खड्गधारी स्फुरन्नास्ते निरृतिर्निजशक्तियुक् वारुण्यां वरुणो राजा पाशधारी प्रतापवान् महाझषसमारूढो वारुणीमदविह्वलः निजशक्तिसमायुक्तो निजयादो गणान्वितः समास्ते वारुणे लोके वरुणानीरताकुलः वायुकोणे वायुलोको वायुस्तत्राधितिष्ठति वायुसाधनसंसिद्धयोगिभिः परिवारितः ध्वजहस्तो विशालाक्षो मृगवाहनसंस्थितः मरुद्गणैः परिवृतो निजशक्तिसमन्वितः उत्तरस्यां दिशि महान्यक्षलोकोऽस्ति भूमिपा यक्षाधिराजस्तत्रास्ते वृद्धिरुद्यादिशक्तिभिः नवभिर्निधिभिर्युक्तस्तुन्दिलोधननायकः मणिभद्रः पूर्णभद्रो मणिमान्मणिकन्धरः मणिभूषो मणिस्रग्वी मणिकार्मुकधारकः इत्यादि यक्षसेनानी सहितो निजशक्तियुक् ईशानकोणे संप्रोक्तो रुद्रलोको महत्तरः अनर्घ्यरत्नखचितो यत्र रुद्रोऽधिदैवतम् मन्युमान्दीप्तनयनो बद्धपृष्टमहेशुधिः स्फूर्जद्धनुर्वामहस्तोऽधिज्यधन्वभिरावृतः स्वसमानैरसङ्ख्याता रुद्रैः शूलवरायुधैः विकृतास्यैकराळास्यैर्वमद्वह्निभिरास्यतः दशहस्तैश्शतकरैः सहस्रभुजसंयुतैः दशपादैर्दशग्रीवैस्त्रिनेत्रैरुग्रमूर्तिभिः अन्तरिक्षचरा ये च भूमिचरा स्मृताः रुद्राध्याये स्मृता रुद्रास्तैः सर्वैश्च समावृतः रुद्राणीकोटिसहितो भद्रकल्यादिमातृभिः नानाशक्तिसमाविष्टढामर्यादिगणावृतः वीरभद्रादिसहितो रुद्रो राजन्विराजते मुण्डमालाधरो नागवलयो नागकन्धरः व्याघ्रचर्मपरीधानो गजचर्मोत्तरीयकः चिताभस्माङ्गलिप्ताङ्गः प्रमदादिगणावृतः निनदड्डमरुध्वानैर्बधिरीकृतदिङ्मुखः अट्टहासास्फोटकशब्दैः सन्त्रासिनभस्तलः भूतसङ्घसमाविष्टो भूतावासो महेश्वरः ईशानदिक्पतिः सोऽयं नाम्ना चेशान एव च इति श्रीदेवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां द्वादशस्कन्धे दशमोऽध्यायः अथ एकादशोऽध्यायः श्रीमात्रे नमः मणिद्वीपवर्णनलो రెండవ భాగం అంటే ఏకాదశోధ్యాయం ద్వాదశ స్కందంలో ఏకాదశోధ్యాయం వ్యాసంవాచ పుష్పరాగమయాదగ్రే కుంకుమారుణ విగ్రహ పద్మరాగమయ సాలో మధ్యే భూశ్చైవ తాదృశీ
दशयोजनवान्दैर्घ्ये गोपुरद्वारसंयुतः तन्मणिस्तम्भसंयुक्ता मण्डपाशतशो नृपा मध्ये भुवि समासीना चतुष्षष्टिमिताः कलाः नानायुधधरा वीरा रत्नभूषणभूषिताः प्रत्येकलोकस्तासां तु तत्तल्लोकस्य नायकाः समन्तात् पद्मरागस्य परिवार्य स्थिताः सदा स्वस्वलोकजनैर्जुष्टा स्वस्ववाहनहेतिभिः तासां नामानि वक्ष्यामि शृणुत्वं जनमेजया पिङ्गलाक्षे विशालाक्षे समृद्धिर्वृद्धिरेव च श्रद्धा स्वाहा स्वधाभिज्ञा माया संज्ञा वसुन्धरा त्रिलोकधात्री सावित्री गायत्री त्रिदशेश्वरी सुरूपा बहुरूपा च स्कन्दमाताच्युतप्रिया विमला चामला तद्वद्वरुणी पुनरारुणी प्रकृतिर्विकृतिसृष्टिः स्थितिः संहृतिरेव च संध्या माता सती हंसी मर्तिका वज्रिका परा देवमाता भगवती देवकी कमलासना त्रिमुखी सप्तमुख्यन्या सुरासुरविमर्दिनी लम्बोष्ठी चोध्वकेशी च बहुशीर्षा वृकोदरी रथरेखा ह्वया पश्चाश्चशिरेखा तथा परा गगनवेगा पवनवेगा चैव ततः परम् अग्रे भुवनपाला सा तत्पश्चान्मदनातुरा अनङ्गानङ्गमधना तथैवानङ्गमेखला अनङ्गकुसुमा पश्चाद्विश्वरूपा सुरादिका क्षयङ्करी भवेच्छक्तिरक्षोभ्या च ततः परम् सत्यवादिन्यथ प्रोक्ता बहुरूपा शुचिव्रता उदाराख्या च वागीशी चतुष्षष्टिमिता स्मृताः ज्वलज्जिह्वाननाः सर्वा वमन्त्यो वह्निमुल्बणम् जलं पिबामः सकलं संहारामो विभावसुम् पवनं स्तम्भयामोऽद्य भक्षयामोऽखिलं जगत् इति वाचं सङ्गिरन्ते क्रोधसंरक्तलोचनाः चापबाणधराः सर्वा युद्धायैवोत्सुकाः सदा दंष्ट्रा कटकटारावैर्बधिरीकृतदिङ्मुखाः पिङ्गोर्ध्वकेश्च सम्प्रोक्ताश्चापबाणधराः सदा शताक्षौहिणिकासेनाप्येकैकस्याः प्रकीर्तिता एकैकशक्तेः सामर्थ्यं लक्षब्रह्माण्डनाशने शताक्षौहिणिकासेना तादृशी नृपसत्तमा किं न कुर्याज्जगत्यस्मिन्न शक्यं वक्तुमेव तत् सर्वापि युद्धसामग्री तस्मिन् साले स्थिता मुने रथानां गणना नास्ति हयानां करिणां तथा शस्त्राणां गणना तद्वद्गणानां गणना तथा पद्मरागमयादग्रे गोमेधमणिनिर्मितः दशयोजनदैर्घ्येण प्राकारो वर्तते महान् भास्वज्जपाप्रसूनाभो मध्यभूस्तस्य तादृशी गोमेदकल्पितान्येव तत्त्वासि सदनानि च पक्षिणस्तम्भवर्याश्च वृक्षा वाप्यस्सरांसि च गोमेदकल्पिता एव कुङ्कुमारुणविग्रहः तन्मध्यस्था महादेव्यो द्वात्रिंशक्तयः स्मृताः नानाशस्त्रप्रहरणा गोमेदमणिभूषिताः प्रत्येकलोकवासिन्यः परिवार्य समन्ततः गोमेदसाले सन्नद्धाः पिशाच वदना नृपा स्वर्लोकवासिभिर्नित्यं पूजिताश्चक्रबाहवः क्रोधरक्ते क्षणाभिन्दी पचच्छिन्दिदहेति च वदन्ति सततं वाजं युद्धोत्सुकहृदन्तराः एकैकस्या महाशक्तेर्दशाक्षौहिणिकामता सेना तत्राप्येकशक्तिर्लक्षब्रह्माण्डनाशिनी तादृशीनां महासेना वर्णनीया कथं नृपा रथानां नैव गणना वाहनानां तथैव च सर्वयुद्धसमारम्भस्तत्र देव्या विराजते तासां नामानि वक्ष्यामि पापनाशकराणि च विद्या ह्रीपुष्टयः प्रज्ञासिनी वालीकुहुस्तथा रुद्रावीर्या प्रभानन्दा पोषिणी रुद्दिदा शुभा
कालरात्रिर्महारात्रिर्भद्रकालीकपर्थिनी विकृतीर्दण्डिनी मुण्डिन्यौ सेन्दुखण्डा शिखण्डिनी निशुम्भशुम्भमदिनी महिषासुरमर्दिनी इन्द्राणी चैव रुद्राणी शङ्करार्थशरीरिणी नारी नारायणी चैव त्रिशूलिन्यपि पालिनी अम्बिकाह्लादिनी पश्यादित्ये वंशक्तयः स्मृताः यद्येताः कुपिता देव्यस्तदा ब्रह्माण्डनाशनम् पराजयो न चैतासां कदाचित् क्वचिदस्ति हि गोमेदकमयादग्रे सद्वज्रमणिनिर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वारसंयुतः कपाटशृङ्गलाबद्धो नववृक्षसमुज्ज्वलः सालस्तन्मध्यभूम्यापि सर्वं हीरमयं स्मृतं गृहाणि वीधयोरध्या महामार्गाङ्गणानि च वृक्षालवालतरवस्सारङ्गापि तादृशाः दीर्घिकाश्रेण यो वाप्यस्तटाकाः कूपसंयुताः तत्र श्रीभुवनेश्वर्या वसन्ति परिचारिकाः एकैकालक्षदासीभिः सेविता मदगर्विताः तालवृन्तधराः काश्चिच्च शकाढ्यकराम्बुजाः काश्चित्ताम्बूलपात्राणि धारयन्त्योतिगर्विताः काश्चिद्युच्छत्रधारिण्यश्चामराणाम्बिधारिकाः नानावस्त्रधराः काश्चित्काश्चित्पुष्पकराम्बुजाः नानादर्शकराः काश्चित्काश्चित्कुङ्कुमलेपनम् धारयन्त्यः कज्जलम् च सिन्दूरचषकम्बरा काश्चिच्चित्रकनिर्मात्यः पादसंवाहने रताः काश्चित्तु भूषाकारिण्यो नानाभूषाधराः पराः पुष्पभूषणनिर्मात्र्यः पुष्पशृङ्गारकारिकाः नानाविलासचतुराः बह्य एवं विधाः पराः निबद्धपरिधानीया युवत्यः सकला अपि देवी कृपाले शवशात्तुच्छीकृतजगत्त्रयाः एतादूत्यस्मृता देव्यशृङ्गारामदगर्विताः तासां नामानि वक्ष्यामि शृणु मे नृपसत्तमा अनङ्गरूपा प्रथमाप्यनङ्गमदना परा तृतीया तु ततः प्रोक्ता सुन्दरी मदनातुरा ततो भुवनवेगा स्यात्तथा भुवनपालिका स्यात्सर्वशिशिरानङ्गा वदनानङ्गमेखला विद्युद्दामसमानाङ्ग्यः फणत्काञ्चीगुणान्विताः रणन्मञ्जीरचरणा बहिरन्तरितस्ततः धावमानास्तु शोभन्ते सर्वा विद्युल्लतोपमाः कुशलाः सर्वकार्येषु वेत्रहस्ताः समन्ततः अष्टदिक्षुतधैतासां प्राकाराद्बहिरेव च सदनानि विराजन्ते नानावाहनहेतिभिः वज्रसालादग्रभागे सालो वैडूर्यनिर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वारभूषितः वैडूर्यभूमिः सर्वापि गृहाणि विविधानि च वीथ्योरध्या महामार्गाः सर्वे वैडूर्यनिर्मिताः वापीकूपतटाकाश्च स्रवन्तीनां तटानि च वालुका चैव सर्वापि वैडूर्यमणिनिर्मिता तत्राष्टदिक्षु परितो ब्राह्म्यादीनां च मण्डलम् निजैर्गणैः परिवृतं भ्राजते नृपसत्तमा प्रतिब्रह्माण्डमात्रूणां तासमष्टयैरिताः ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही च तथेन्द्राणि चामुण्डा सप्तमातरः अष्टमी तु महालक्ष्मीर्नाम्ना प्रोक्तास्तु मातरः ब्रह्मरुद्रादिदेवानां समाकारास्तु तास्मृताः जगत्कल्याणकारिण्यस्वस्वसेनासमावृताः तत्सालस्य चतुर्द्वार्षु वाहनानि महेशितुः सज्जानि नृपते सन्ति सालङ्काराणि नित्यशः दन्तिनः कोटिशो वाहः कोटिश्चशबिकास्तथा हंसा सिंहाश्च गरुडा मयूरा वृषभास्तथा तैर्युक्तास्यन्दनास्तद्वत्कोटिशो नृपनन्दना पार्ष्णिग्राहसमायुक्ता ध्वजैराकाशचुम्बिनः कोटिशस्तु विमानानि नानाचिह्नान्वितानि च
नानावादित्रयुक्तानि महाध्वजयुतानि च वैडूर्यमणिसालस्याप्यग्रे सालः परस्मृतः दशयोजनतुङ्गोऽसाविन्द्रनीलाश्मनिर्मितः तन्मध्यभूस्तथा वीथ्यो महामार्गा गृहाणि च वापीकूपतटाकाश्च सर्वे तन्मणिनिर्मिताः तत्र पद्मं तु सम्प्रोक्तं बह्योजनविस्तृतं षोडशारं दीप्यमानं सुदर्शनमिवापरं तत्र षोडशशक्तीनां स्थानानि विविधानि च सर्वोपस्करयुक्तानि समृद्धानि वसन्ति हि तासां नामानि वक्ष्यामि शृणु मे नृपसत्तमा कराळी विकराळी च तथो मा च सरस्वती श्रीदुर्घोषा तथा लक्ष्मी श्रुतिश्चैव स्मृतिर्धृतिः श्रद्धा मेधा मतिः कान्तिरार्या षोडशशक्तयः नीलजीमूतसङ्काशाः करवालकराम्बुजाः समाः खेटकधारिण्यो युद्धोपक्रान्तमानसाः सेनान्यः सकलायेता श्रीदेव्या जगदीशितुः प्रतिब्रह्माण्डसंस्थानां शक्तीनां नायिका स्मृताः ब्रह्माण्डक्षोभकारिण्यो देवी शक्त्युपबृंहिताः नानारथसमारूढा नानाशक्तिभिरन्विताः एतत्पराक्रमं वक्तुं सहस्रास्योऽपि न क्षमः इन्द्रनीलमहासालादग्रे तु बहुविस्तृतः मुक्ता प्राकार उदितो दशयोजनदैर्घ्यवान् मध्यभूः पूर्ववत्प्रोक्ता तन्मध्येश्च दळाम्बुजम् मुक्ता मणिगणाकीर्णं विस्तृतं तु सकेसरं तत्र देवी समाकारा देव्यायुधधरा सदा सम्प्रोक्ताष्टमन्त्रिण्यो जगद्वार्ता प्रबोधिकाः देवी समानभोगास्ता इङ्गितज्ञास्तु पण्डिताः कुशलाः सर्वकार्येषु स्वामिकार्यपरायणाः देव्यभिप्रायबोध्यस्ताश्चतुरा अतिसुन्दराः नानाशक्तिसमायुक्ताः प्रतिब्रह्माण्डवर्तिनां प्राणिनां ताः समाचारं ज्ञानशक्त्या विदन्ति च तासां नामानि वक्ष्यामि मत्तः शृणु नृपोत्तमा अनङ्गकुसुमा प्रोक्ताप्यनङ्गकुसुमातुरा अनङ्गमदना तद्वदनङ्गमदनातुरा भुवनपाला गगनवेगा चैव ततः परं शशिरेखा च गगनरेखा चैव ततः परं पाशां कुशवरा भीतिधरः अरुणविग्रहः विश्वसम्बन्धिनीं वार्तां बोधयन्ति प्रतिक्षणं मुक्तासालादग्रभागे महामारकतोपरः सालोत्तमः समुत्तिष्टो दशयोजनदैर्घ्यवान् नानासौभाग्यसंयुक्तो नानाभोगसमन्वितः मध्यभूस्तादृशी प्रोक्ता सदनानि तथैव च षट्कोणमत्र विस्तीर्णं कोणस्था देवताश्रृणु पूर्वकोणे चतुर्वक्त्रो गायत्रीसहितो विधिः कुण्डिकाक्षगुणाभीतिदण्डायुधरः परः तदायुधरः देवी गायत्री परदेवता वेदाः सर्वे मूर्तिमन्तः शास्त्राणि विविधानि च स्मृतयश्च पुराणानि मूर्तिमन्ति वसन्ति हि ये ब्रह्मविग्रहाः सन्ति गायत्रीविग्रहाश्च ये व्याहृतीनां विग्रहाश्च ते नित्यं तत्र सन्ति च रक्षः कोणे शङ्खचक्रगदाम्बुजकराम्बुजा सावित्री वर्तते तत्र महाविष्णुश्च तादृशः ये विष्णुविग्रहाः सन्ति मत्स्यकूर्मादयोऽखिलाः सावित्री विग्रहा ये च ते सर्वे तत्र सन्ति हि वायुकोणे परश्वक्षमालाभयवरान्वितः महारुद्रो वर्ततेऽत्र सरस्वत्यपि तादृशी ये ये तु रुद्रभेदास्युर्दक्षिणास्यादयो नृपा गौरीभेदाश्च ये सर्वे ते तत्र निवसन्ति हि चतुष्षष्ट्यागमा ये च ये चान्येऽप्यागमा स्मृताः ते सर्वे मूर्तिमन्तश्च तत्र वै निवसन्ति हि अग्निकोणे रत्नकुम्भं तथा मणिकरण्डकं दधानोनिजहस्ताभ्यां कुबेरोधनदायकः नानावीधिसमायुक्तो महालक्ष्मीसमन्वितः
देव्या निधिपतिस्वास्ते स्वगणैः परिवेष्टितः वारुणे तु महाकोणे मदनोरतिसंयुतः पाशाङ्कुशधनुर्बाणधरो नित्यं विराजते शृङ्गारामूर्तिमन्तस्तु तत्र सन्निहिताः सदा ईशानकोणे विघ्नेशो नित्यं पुष्टिसमन्वितः पाशाङ्कुशधरो वीरो विघ्नहर्ता विराजते विभूतयो गणेशस्य यायाः सन्ति नृपोत्तमा ताः सर्वाणि वसन्त्यत्र महेश्वर्या समन्विताः प्रतिब्रह्माण्डसंस्थानां ब्रह्मादीनां समष्टयः एते ब्रह्मादयः प्रोक्ता सेवन्ते जगदीश्वरीं महामारकतस्याग्रे शतयोजनदैर्घ्यवान् प्रवालसालोऽस्त्यपरः कुङ्कुमारुणविग्रहः मध्यभूस्तादृशी प्रोक्ता सदनानि च पूर्ववत् तन्मध्ये पञ्चभूतानां स्वामिन्यः पञ्च सन्ति च रुल्लेखा गगनारक्ता चतुर्थी तु कराळिका महोच्चुष्मा पञ्चमी च पञ्चभूतसमप्रभाः पाशाङ्कुशवराभीतिधारिण्योमितभूषणाः देवी समानवेषाढ्या नवयौवनगर्विताः प्रवालसालादग्रे तु नवरत्नविनिर्मितः बहुयोजनविस्तीर्णो महासालोऽस्ति भूमिपा तत्र चाम्नाय देवीनां सदनानि बहून्यपि नवरत्नमयान्येव तटाकाश्च सरांसि च श्रीदेव्या एव तारास्युस्ते तत्र निवसन्ति हि महाविद्या महाभेदाः सन्ति तत्रैव भूमिपा निजावरणदेवीभिर्निजभूषणवाहनैः सर्वा देव्यो विराजन्ते कोटिसूर्यसमप्रभाः सप्तकोटिमहामन्त्रदेवताः सन्ति तत्र हि नवरत्नमयादग्रे चिन्तामणिगृहं महत् तत्रत्यं वस्तुमात्रं तु चिन्तामणिविनिर्मितं सूर्योद्गारोपलैस्तद्वच्चन्द्रोद्गारोपलैस्तथा विद्युत्प्रभोपलैस्तम्भाः कल्पितास्तु सहस्रशः येषां प्रभाभिरन्तस्थं वस्तु किञ्चिन्न दृश्यते इति श्रीदेवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां द्वादशस्कन्धे एकादशोऽध्यायः अथ द्वादशोऽध्यायः श्रीमात्रि नमः దేవీ భాగవత అంతర్గతంగా సాగుతున్నటువంటి మణిద్వీప వర్ణనలో మూడవ భాగం ద్వాదశ స్కందంలో ద్వాదశ అధ్యాయం చింతామణి గృహ నివాసం యొక్క వర్ణన సాగుతోంది అధ్యాయంలో ప్రారంభించుకుందాం. వ్యాస ఉవాచ తదేవ దేవి సదనం మధ్యభాగే విరాజతే సహస్రస్తంభ సంయుక్తాశ్చత్వారస్తేషు మండపాః शृङ्गारमण्डपश्चैको मुक्तिमण्डप एव च ज्ञानमण्डपसंज्ञस्तु तृतीयः परिकीर्तितः एकान्तमण्डपश्चैव चतुर्थः परिकीर्तितः नानावितानसंयुक्ता नानाधूपैस्तु धूपिताः कोटिसूर्यसमाः कान्त्या भ्राजन्ते मण्डपाशुभाः तन्मण्डपानां परितः काश्मीरवनिका स्मृता मल्लिकाकुन्दवनिका यत्र पुष्पलका स्थिताः असङ्ख्याता मृगमदैः पूरितास्तत्र वा नृपा महापद्माटवी तद्वद्रत्नसोपाननिर्मिता सुधारसेन सम्पूर्णा गुञ्जन्मत्तमधुव्रता हंसकारण्डवाकीर्णा गन्धपूरितदिक्तटा वनिकानां सुगन्धैस्तो मणिद्वीपं सुवासितम् शृङ्गारमण्डपे देव्यो गायन्ति विविधैस्वरैः सभासदो देववरा मध्ये श्रीजगदम्बिका मुक्तिमण्डपमध्ये तु मोचयत्यनिशं शिवा ज्ञानोपदेशं कुरुते तृतीये नृपमण्डपे चतुर्थमण्डपे चैव जगद्रक्षाविचिन्तनं मन्त्रिणी सहिता नित्यं करोति जगदम्बिका चिन्तामणिगृहे राजन् शक्तितत्त्वात्मकैः परैः सोपानैर्दशभिर्युक्तो मञ्चकोऽप्यधिराजते ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः एते मञ्चकुराः प्रोक्ताः फलकस्तु सदाशिवः तस्योपरि महादेवो भुवनेशो विराजते
या देवी निज लीलार्थं द्विधा भूता बभूवः सृष्ट्यादौ तु स एवायं तदार्थाङ्गो महेश्वरः कन्दर्पदर्पनाशोऽद्यत्कोटिकन्दर्पसुन्दरः पञ्चवक्त्रस्त्रिनेत्रश्च मणिभूषणभूषितः हरिणाभीतिपरशून्वरञ्च निजबाहुभिः दधानषोडशाब्दोऽसौ देवः सर्वेश्वरो महान् कोटिसूर्यप्रतीकाशश्चन्द्रकोटिसुशीतलः शुद्धस्फटिकसङ्काशस्त्रिनेत्रश्चीतलद्युतिः वामाङ्के सन्निषण्णास्य देवी श्रीभुवनेश्वरी नवरत्नगणाकीर्णकाञ्चीदामविराजिता तप्तकाञ्चनसन्नद्धवैडूर्याङ्गदभूषणा कनश्चीचक्रताटङ्कविटङ्कवदनाम्बुजा ललाटकान्तिविभवविजितार्थसुधाकरा बिम्बकान्तितिरस्कारी रदच्छदविराजिता लसत्कुङ्कुमकस्तूरी तिलकोद्भासितानना दिव्यचूडामणिस्फारा चञ्चच्चन्द्रकसूर्यका उद्यत्कविसमस्वच्छनासाभरणभासुरा चिन्ताकलम्बितस्वच्छमुक्ता गुच्छविराजिता पटीरपङ्ककर्पूरकुङ्कुमालङ्कृतस्तनी विचित्रविविधा कल्पा कम्बुसङ्काशकन्धरा दाढिमीफलबीजाभदन्तपङ्क्तिविराजिता अनर्घ्यरत्नघटितमुकुटाञ्चितमस्तका मत्तालिमाला विलसदलकाढ्यमुखाम्बुजा कलङ्ककार्ष्यनिर्मुक्तशरश्चन्द्रनिभानना जाह्नवीसलिलावर्तशोभिनाभिविभूषिता माणिक्यशकलाबद्धमुद्रिकाङ्गुलिभूषिता पुण्डरीकदळाकारनयनत्रयसुन्दरी कल्पिताच्छमहारागपद्मरागोज्ज्वलप्रभा रत्नकिङ्किणिकायुक्तरत्नकङ्कणशोभिता मणिमुक्तासरापारलसत्पदकसन्ततिः रत्नाङ्गुलिप्रवितप्रभाजाललसत्करा कञ्चुकीगुम्फितापारा नानारत्नततिद्युतिः मल्लिकामोदिधम्मिल्लमल्लिकालिसरावृता सुवृत्तनिबिडोत्तुङ्गकुचभारलसा शिवा वरपाशाङ्कुशाभीतिलसद्बाहुचतुष्टया सर्वशृङ्गारवेषाढ्या सुकुमाराङ्गवल्लरी सौन्दर्याधारा सर्वस्वा निर्व्याजकरुणामयी निजसल्लापमाधुर्या विनिर्भत्सितकच्छपी कोटिकोटीरबिन्दूनां कान्तिं या बिभ्रती परा नानासखीभिर्दासीभिस्तथा देवाङ्गनाधिभिः सर्वाभिर्देवताभिस्तु समन्तात्परिवेष्टिता इच्छाशक्त्या ज्ञानशक्त्या क्रियाशक्त्या समन्विता लज्जातुष्टिस्तथा पुष्टिः कीर्तिः कान्तिक्षमादया बुद्धिर्मेधा स्मृतिर्लक्ष्मी मूर्तिमत्योऽङ्गना स्मृताः जया च विजया चैवाप्यजिता चापराजिता नित्या विलासिनी दोग्ध्री त्वघोरा मङ्गला नवा पीठशक्तय एतास्तु सेवन्ते यां पराम्बिकां यास्यास्तु पार्श्वभागेस्तो निधीतौ शङ्खपद्मकौ नवरत्नवहा नद्यस्तथा वैकाञ्चनस्रवाः सप्तधातुवः नद्यो निधिभ्यां तु विनिर्गताः सुधा सिन्ध्वन्तगामिन्यस्ताः सर्वा नृपसत्तमा सा देवी भुवनेशानि तद्वामाङ्के विराजते सर्वेशत्वं महेशस्य यत्सङ्गा देवनान्यथा चिन्तामणिगृहस्यास्य प्रमाणं शृणु भूमिपा सहस्रयोजनायामं महान्तत्तत्प्रचक्षते तदुत्तरे महाशालाः पूर्वस्माद्विगुणाः स्मृताः अन्तरिक्षगतं त्वेतन्निराधारं विराजते सङ्कोशश्च विकासश्च जायतेऽस्य निरन्तरं वटवत्कार्यवशतः प्रलये सर्जने तथा शालानां चैव सर्वेषां सर्वकान्तिपरावधि चिन्तामणिगृहं प्रोक्तं यत्र देवी महोमयी ये ये उपासकाः सन्ति प्रतिब्रह्माण्डवर्तिनः देवेषु नागलोकेषु मनुष्येष्वितरेषु च त्रिदेव्यास्ते च सर्वेऽपि व्रजन्तत्रैव भूमिपा देवीक्षेत्रे ये त्यजन्ति प्राणान् देव्यर्चने रताः ते सर्वे यान्ति तत्रैव यत्र देवी महोत्सवा घृतकुल्या दुग्धकुल्या दधिकुल्या मधुस्रवाः
स्यन्दन्ति सरितत्सर्वास्तथा मृतवहाः पराः द्राक्षारसवहाः काञ्चिज्जम्बूररसवाः पराः आम्रेक्षुरसवाहिन्योऽस्नत्यस्तास्तु सहस्रशः मनोरथफलावृक्षा वाप्यः कूपास्तथैव च यथेष्टपानफलदानन्यूनं किञ्चिदस्ति हि न रोगपलितं वापि जरा वापि कदाचन न चिन्ता न च मात्सर्यं कामक्रोधादिकं तथा सर्वे युवानसस्त्रीका सहस्रादित्यवर्चसः भजन्ति सततं देवीं तत्र श्रीभुवनेश्वरीं केचित् सलोकतापन्नाः केचित् सामीप्यतां गताः सरूपतां गताः केचित् साश्रितां च परे गताः यास्तु देवतास्तत्र प्रतिब्रह्माण्डवर्तिनां समष्टयस्थितास्तास्तु सेवन्ते जगदीश्वरीं सप्तकोटिमहामन्त्रा मूर्तिमन्त उपासते महाविद्याश्च सकला साम्यावस्थात्मिकां शिवां कारणब्रह्मरूपां तां मायाशबलविग्रहाम् इत्थं राजन्मया प्रोक्तं मणिद्वीपं महत्तरं न सूर्यचन्द्रौ नो विद्युत्कोटयोग्निस्तथैव च एतस्य भासा कोट्यंशा कोट्यंशेनापि ते समाः क्वचिद्विद्रुमसङ्काशं क्वचिन्मरकतच्छवी विद्युत्भानुसमुच्छाया मध्यसूर्यसमं क्वचित् विद्युत्कोटिमहाधारा सारकान्तिततं क्वचित् क्वचित् सिन्दूरनीलेन्द्रमाणिक्यसदृशच्छवी हीरसारा महागर्भथगत्थगितदिक्तटं कान्त्यादावानरसमं तप्तकाञ्चनसन्निभं क्वचिच्चन्द्रोपलोद्गारं सूर्योद्गारं च कुत्रचित् रत्नशृङ्गिसमायुक्तं रत्नप्राकारगोपुरं रत्नपत्रैरत्नफलैर्वृक्षैश्च परिमण्डितं नृत्यन्मयूरसङ्घैश्च कपोतरणितोज्ज्वलं कोकिलाकाकलीलापैः शुकलापैश्च शोभितं सुरम्यरमणीयाम्बुलक्षावधिसरोवृतं तन्मध्यभागविलसद्विकचद्रत्नपङ्कजैः सुगन्धिभिः समन्तात्तु वासितं शतयोजनं मन्दमारुतसम्भिन्नचलद्रुमसमाकुलं चिन्तामणिसमूहानां ज्योतिषावितताम्बरं रत्नप्रभाभिरवितो धगद्धगितदिक्तटं वृक्षव्रातमहागन्धवातव्रातसुपूरितं धूपधूपायितं राजन्मणिदीपायुतोज्ज्वलं मणिजालकसच्चिद्रतरलोदरकान्तिभिः दिग्मोहजनकं चैतद्दर्पणोदरसंयुतम् ऐश्वर्यस्य समग्रस्य शृङ्गारस्याखिलस्य च सर्वज्ञताया सर्वायास्तेजसश्चाखिलस्य वै पराक्रमस्य सर्वस्य सर्वोत्तमगुणस्य च सकलाया दयायाश्च समाप्तिरिह भूपते राज्ञ आनन्दमारभ्य ब्रह्मलोकान्तभूमिषु आनन्दाये स्थिताः सर्वे ते तत्रैवान्तर्भवन्ति हि इति ते वर्णितं राजन्मणिद्वीपं महत्तरं महादेव्याः परं स्थानं सर्वलोकोत्तमोत्तमम् एतस्य स्मरणात् सद्यः सर्वं पापं विनश्यति प्राणोत्क्रमणसन्धौ तु स्मृत्वा तत्रैव गच्छति अध्यायपञ्चकं त्वेतत् पठे नित्यं समाहितः भूतप्रेतपिशाचादिबाधा तत्र भवेन्नहि नवीनगृहनिर्माणे वास्तुयोगे तथैव च पठितव्यं प्रयत्नेन कल्याणं तेन जायते इति ते वर्णितं राजन्मणिद्वीपं महत्तरं महादेव्याः परं स्थानं सर्वलोकोत्तमोत्तमम् एतस्य स्मरणात् सद्यः सर्वं पापं विनश्यति प्राणोत्क्रमणसन्धौ तु स्मृत्वा तत्रैव गच्छति अध्यायपञ्चकं त्वेतत् पठे नित्यं समाहितः भूतप्रेतपिशाचादिबाधा तत्र भवेन्नहि नवीनगृहनिर्माणे वास्तुयोगे तथैव च पठितव्यं प्रयत्नेन कल्याणं तेन जायते इति श्रीदेवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां द्वादशस्कन्धे द्वादशोऽध्यायः जगदम्ब विश्वपालिनी माता की जय।